सप्तषष्टितमः सर्गः सर्गं 67 सीतावचनानुवादः। एवमुक्तस्तु हनुमान् राघवेण महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे। इदमुक्तवती देवी जानकी पुरुषर्षभ पूर्ववृत्तमभिज्ञानं चित्रकूटे यथा तथं सुखसुप्ता त्वया सार्धं जानकी पूर्वमुत्थिता वायसः सहसोत्पत्य विररादस्तनान्तरे पर्यायेण च सुप्तस्त्वं देव्यङ्के भरताग्रज पुनश्च किल पक्षी स देव्या जनयति व्यताम् पुनः पुनरुपागम्य विररादभृशं किल ततस्त्वं बोधितस्तस्याः शोणितेन समुक्षितः वायसेन च तेनैव सततं बाध्यमानया बोधितः किल देव्या त्वं सुखसुप्तः परन्तप तां तु दृष्ट्वा महाबाहो दारिताञ्च स्तनान्तरे आशीविष इव क्रुद्धो निःश्वसन्नभ्यभाषताः नखाग्रैकेन ते भीरु दारितं तु स्तनान्तरं कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना निरीक्षमानः सहसा वायसं समवैक्षताः नखैः सरुधिरैस्तीक्ष्णैः तामेवाभिमुखं स्थितं सुतः किल सशक्रस्य वायसः पततां वरः धरान्तरचर शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहो कोपसंवर्तिते क्षणः वायसे त्वं कृताः क्रूरां मतिं मतिमतां वर सदर्पं संस्थरात् गृह्य ब्रह्मास्त्रेण ह्ययोजयः सदीप्त इव कालाग्निः जज्वालाभिमुखः खगं क्षिप्तवांस्त्वं प्रदीप्तं हि दर्भं तं वायसं प्रति ततस्तु वायसं दीप्तः सदर्भोऽनुजगामः सपित्रा च परित्यक्तः सुरैश्च समहर्षिभिः त्रीन् लोकान् सम्परिक्रम्य त्रातारं नाधिगच्छति पुनरेवागतस्त्रस्तः त्वत्सकाशमरिन्दम सतं निपतितं भूमौ शरण्यः शरणागतं वदार्हमपि काकुत्स्थ कृपया पर्यपाल्ययः मोगमस्त्रं न शक्यं तु कर्तुमित्येव राघव भवांस्तस्याक्षिकाकस्य हिनस्ति स्म स दक्षिणं राम त्वां स नमस्कृत्य राज्ञे दशरथाय च विसृष्टस्तु तदा काकः प्रतिपेदे स्वमालयम् एवमस्त्रविदां श्रेष्ठः सत्त्ववाञ्शीलवानपि किमर्थमस्त्रं रक्षसु न योजयति राघवः न नागानापि गन्धर्वा नासुरा न मरुद्गणाः न च सर्वे रणे शक्ता रामं प्रति समासितुं तस्य वीर्यवतः कश्चित् यद्यस्ति मयि सम्भ्रमः क्षिप्रं शुनिशितैर्बाणैः हन्यतां युधि रावणः भ्रातुरादेशमाज्ञाय लक्ष्मणो वा परन्तपः स किमर्थं नरवरो न मां रक्षति राघवः शक्तौ तौ पुरुषव्याघ्रौ वाय्वग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चिन् महदस्ति न संशयः समर्थौ सहितौ यन्मां नावेक्षेते परन्तपौ वैदेह्या वचनं श्रुत्वा करुणं साश्रुभाषितं पुनरप्यहमार्यां ताम् इदं वचनमब्रवम् त्वच्छोकविमुखो रामो देवि सत्येन ते शपे रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते कथञ्चित् भवति दृष्टा न कालः परिशोचितुम् इमं मुहूर्तं दुःखानाम् अन्तं द्रक्ष्यसि भामिनि तावुभौ नरशार्दूलौ राजपुत्रावनिन्दितौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे रौद्रं रावणं सह बान्धवं राघवस्त्वां वरारोहे स्वां पुरीं नयते ध्रुवं यत्तु रामो विजानीयात् अभिज्ञानमनिन्दिते प्रीतिसंजननं तस्य परदातुं त्वामिहार्हसि साभिवीक्ष्य दिशः सर्वा
वेण्योद्ग्रथनमुत्तमम् मुक्त्वा वस्त्रात् ददौ मह्यम् मणिमेतं महाबल प्रतिगृह्य मणिम् दिव्यम् तव हेतो रघुत्वः शिरसा ताम् प्रणम्यार्याम् अहमागमने त्वरे गमने च कृतोत्साहम् अवेक्ष्य वरवर्णिनि विवर्धमानम् च हिमाम् उवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पसन्दिग्धभाषिणी ममोत्पतन सम्भ्रान्ता शोकवेगसमाहता मामुवाच ततः सीता सभाग्योऽसि महाकपे यद्रक्ष्यसि महाबाहुम् रामम् कमललोचनम् लक्ष्मणम् च महाबाहुम् देवरम्ये यशस्विनम् सीतयाप्येव मुक्तोऽहम् अब्रवम् मैथिलीम् प्रति पृष्ठमारोह मे देवी क्षिप्रम् जनकनन्दिनी यावत्ते दर्शयाम् यद्य स सुग्रीवम् स लक्ष्मणम् राघवम् मे महाभागे भर्तारमसि ते क्षणे साब्रवीन्माम् ततो देवी नैष धर्मो महाकपे यत्ते पृष्ठम् सिषेवेऽहम् श्ववशा हरिपुङ्गव पुरा तु यदहम् वीर स्पृष्टा गात्रेषु रक्षसा तत्राहम् किम् करिष्यामि कालेनोपनिपीडिता गच्छ त्वम् कपिशार्दूल यत्र तौ नृपते सुतौ इत्येवम् सा समाभाष्य भूय सन्देशमास्थिता हनुमन् सिंह सङ्काशा उभौ तौ रामलक्ष्मणौ सुग्रीवम् च सहामात्यम् सर्वान् ब्रूयाह्यनामयम् यथा च स महाबाहुः माम् तारयति राघवः अस्माद्धुःखाम्बुसंरोधात् त्वम् समाधातुमर्हसि इमम् च तीव्रम् मम शोकवेगम् रक्षोभिरेभिः परिभर्त्सनम् च ब्रूयास्तु रामस्य गतः समीपम् शिवश्च ते ध्वास्तु हरिप्रवीर एतत्तवार्या नृपराजसिंह सीता वचः प्राह विषादपूर्वम् एतच्च बुद्ध्वा गदितम् मया त्वम् श्रद्धस्व सीताम् कुशलाम् समग्राम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 67तमः सर्गः।